नमो नमः। नत्वा सरस्वतीं देवीं शुद्धां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ संज्ञा प्रकरणम्। ऐ उण ऋ ऋक ए ओं ऐ औच हय वरट लण इयमंगण नम झभई गढ़ दस जब गढ़ दस खप चटत चट तब कपय सर हल इति माहेश्वराणि सूत्राण्यादि संज्ञार्थानि येषामन्त्या इतः हकारादिसुकार उच्चारणार्थः हलन् मध्ये श्रुतिसंज्ञकः हलन्त्यम् उपदेशे अन्त्यम् हलित् स्यात् उपदेश आद्योच्चारणम् सूत्रे सुदृष्टं पदम् सूत्रान्तरादनुवर्तनीयं सर्वत्र अदर्शनं लोपः प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात् तस्य लोपः तस्येतो लोपः स्यात् अणाद्योऽणाद्यर्थः आदिनन्तेन सहेता अन्त्येनेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा स्यात् यथानिति आ इ उ वर्णानां संज्ञा एव मचाल अलित्यादयः उकालो झर्षु दीर्घपुल्तः ऊश्च वहवाम काज इव कालो यस्य सोच कर्माधार सुदीर्घपुलुत संज्ञा स्यात् सा प्रत्येकमुदात्तादि भेदेन त्रिधा उच्चैरुदात्तः नीचैरुदात्तः समाहारा स्वरितः सा नवविधेय प्रत्येकमनुनासिकत्वाभ्यां रुधा मुखनासिका वचनोनुनासिकः मुख सहित नासिकयोच्चार्यमाणो वर्णोनुनासिक संज्ञा स्यात् तदित्थम् आ इ ऊरि एषां वर्णानां प्रत्येकम् अष्टादश भेदाः लृ वर्णस्य द्वादश तस्य दीर्घाभावात् एकामपि द्वादश तेषां ह्रस्वाभावात् तुल्यस्य बृहत्तमं सवर्णं तालवादिस्थानाभ्यन्तर प्रत्नश्चेते तद्द्वयम् यस्येन तुल्यं तन्मिथः स्ववर्णसंज्ञं स्यात् ऋ वर्णयो मिथा सा वर्ण्यं वाच्यम् अकुः विसर्जनीयानां कण्ठः इचुयसानां तालु ऋटुरसाणां मूर्धा लृटुरसानां दन्तः उपपदमानीयानां मोष्टौ यमङ्गरणानां नासिका च एदैतो कण्ठतालु ओदौतो कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूल्यस्य जिह्वामूलं नासिकानुस्वारस्य इत्नो द्विधा आभ्यन्तरो बाह्यश्च आद्यः पञ्चधा स्पृष्टे सद् विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टवन्तः स्थानाम् ईषत् विवृतमूषणां विवृतं स्वराणां ह्रस्वस्य वर्णस्य प्रयोगे संवृतं प्रक्रिया दशायां तु विवृतमेव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासो नादो घोषो अघोषो अल्पप्राणो महाप्राण उदात्तोनुदात्तः श्वेते चेति खरो विवारः श्वास अघोषाश्च हता संवारा नादा घोषाश्च वर्गाणां प्रथम तृतीय पंचम षड्प्राणः वर्गाणां द्वितीय चतुर्थ षोडश महाप्राणः कादयो मावसानः स्पर्शाण्यणवन्तस्थः सलूष्माणः अचा स्वरः आका आखा इति कखाभ्यां प्राकार्धविसर्गसदृशो जीवामूल्यः आपा आफा इति पफाभ्यां प्राकार्धविसर्गसदृश उपपदमानीयः अंग अह इत्यचा परानुस्वारविसर्गौ अनुदितसवर्णस्य च प्रत्ययः प्रतीयते उपधीयत इति प्रत्ययः अवधीयमानो अनुदितसवर्णसंज्ञा स्यात् अत्रैवाणपरेण लकारेण कुचु टुपु एते उदितः तदेवम् आ इत्यष्टादशानां संज्ञा तथैकारो कारौ इकारस्त्रिंशता एवं लिकारोऽपि एषो द्वादशानामनुनासिकानुनासिकभेदेन यवला तेन अनुनासिकास्तेर्योर्यो संज्ञा परासन्निकर्षा संहिता वर्णानामतिसहिता सन्निधि संहिता संज्ञा स्यात् हलोन्तरा संयोगः आदिभिरव्यवहिता हला संयोग संज्ञा स्युः सुप्तिङन्तं पदं सुबन्तं दिगन्तं च पत्संज्ञं स्यात् अर्थात् संधिः इको यणचि इकास्थाने स्यादति संहितायां विषये सुधि उपास्य इति स्थिते दशमीनिति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यं स्थाने अन्तरतमः प्रसंगे सदृशम् आदेशः स्यात् सुधाया उपास्य इति जाते कनस्य अचा परस्यरो द्वैवाष्ठो नातुचि कृतिधकारस्तुत्वेन सुधाधाया उपास्य इति जाते जलां जस झसि स्पृष्टम् इति पूर्वधकारस्य धकारः संयोगान्तस्य लोपः संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् अलोन्त्यस्य षष्ठी निर्दिष्टो अन्तस्य आदेशः स्यात् इति अलोपे प्राप्तिः प्रतिषेधो वाच्यः शुद्ध्युपास्यः मध्वरिः धात्रांशः लाकृतिः
एचो यवा यावः एचा क्रमादय अव आय आव एते स्युरचि यथा संख्यमनुरेषः समानाम् सम संबंधी विधि यथा संख्यम स्यात् हरये विसर्वे नायका पावकः वान्तो इहि प्रत्यये यकारादौ प्रत्यये परे ओदौ तोरो आव एतौ स्नः त्वभ्यं नाभ्यम् अधिपरिमाणे च दभृतिः कदेङ्गुणः अत एं च गुणसंज्ञा स्यात् खपरस्तत्कालस्य कः परो यस्मात् च तात्परश्च सारिमाणसंकालस्यैव संज्ञा स्यात् आद्मुणः कवर्णादति परे पूर्वपरियोरेव गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे जन्नासिकित उपदेशे नास्कोदित संज्ञा स्यात् प्रतिज्ञां नासिक्याः पाणिनीयाः लसुतिष्ठावर्णेन सहोच्चार्यमाणो रेपो रलयो संज्ञः उरडपरः रि इति त्रिंशतः संज्ञे उक्तं ततस्थाने योर्सारपरः सन्नेव प्रवर्तते कुशलधीतवल्कारः लोपासाकल्यस्य कवर्णपूर्वयो पदान्तयोर्वयो लोपोवाचि परे पूर्वत्र सिद्धं कपालसप्ताध्यायं प्रति त्रिपादसिद्धा त्रिपाद्यामपि पूर्वं प्रतिपरं शास्त्रं सिद्धं हरैः विश्वभिः वृद्धिनादै च कादै च वृद्धिसंज्ञा स्यात् वृद्धिरेचि आदेश परे वृद्धिरेकादेशः स्यात् गुणापवादः कुशलैकत्वं गङ्गौघः देवैश्वर्यं कुशलोत्कण्ठ्यं प्रत्ययधत्युत्सु अवर्णादे जात्योरत्ययधत्योरूढश्च परे वृद्धिरेकादेशः स्यात् उपैति उपैधते प्रस्थौहः यजाद्योक्युः उपेतः मा भवान् प्रेरिधत् अच्छादुहिन्द्रियमुपसङ्ख्यानम् अच्छौहिलीसेनः प्रादुहोधोढेशैषेषु प्रौढः प्रौढिः प्रेषः प्रेष्यः हृदयजा तृतीया समासे सुखेन धृतः सुखार्थः तृतीयेति किं परमर्थः प्रवत्सतर्गम्बलवस्नार्दशानां निर्णे कारणं वत्सतराणम् इत्यादिः उपसर्गः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञासु प्रापरा अपसम अनु आवनि सनिरदु सदुर वि आंग्नि अधि अपि अतिषु उत अभि प्रति परि उप एते प्रादयः भुवादयो धातवः क्रियावाचिनो भुवादयो धातु संज्ञासु उपसर्गादि धातौ अवर्णान्तादुपसर्गाधिकारादौ धातौ परे वृद्धिरेकादेशः स्यात् प्रारच्छति एकपररूपम् अनुपसर्गादेङ्गादौ धातौ पररूपमेकादेशः स्यात् एंगा पदान्तादति पदान्तादेङ्गोति परे पूर्व रूप में एकादेशः स्यात् अचोन्त्यायति अचां मध्ये योन्तासा आदिद्यस्य तट्टि संज्ञं स्यात् सकन्ध्वादिषु रूपं वाच्यं तच्चिते सकन्धु करकन्धु वनिसः आकृतिगणोऽयं मार्तण्डाः ओमाङ्गोष्या ओम यह परे पर रूप में एकादेशः स्यात् शिवाय नमः शिवेहि अंकादिवच्च योऽयमेकादेशः सा पूर्वस्यान्वत्परस्य दिवस् शिवेहि आकाशवर्णे दीर्घः आकाशवर्णे परे पूर्व रूप पर आकाशवर्णे दीर्घः आकाशवर्णे परे पूर्व रूप दीर्घ एकादेशः स्यात् उदैत्यारिः श्रीशः विष्णुदयः उत्तरीकारः एङ्गा पदान्तादति पदान्तादेङ्गोति परे पूर्व रूप एकादेशः स्यात् हरेव विष्णोः सर्वत्र निवासा गो लोके वेदे ते चेङ्गन्तस्य गोरतिव प्रकृतिभावः पदान्ते गोग्रं पदान्ते किं गवि इन्द्रे च सर्वत्र भाषा गो लोके वेदे चेङ्गन्तस्य गोरतिव प्रतिभावः पदान्ते गोग्रं ऐङ्गन्तस्य किं चित्रोग्रं पदान्ते किं गोः अनेकासित सर्वस्य इति प्राप्ते खनिच्च खनिदिरे कालभ्यन्तस्यैव स्यात् अवगस्फोटायनस्य पदान्ते ऐङ्गन्तस्य गौरवं वाचि गवाग्रं गोग्रं पदान्ते किं गवि इन्द्रे च गौरवं स्यादिन्द्रे गवेन्द्रः धूराद्भूते च दूरात् संबोधने वाक्यष्टे पुलुतो वः पुलुत्पद्गृह्या च नित्यम् एते प्रत्ययास्यु आगच्छ किस्व अत्र गोश्चरति ईदुदे द्विवचनं प्रगृह्यम् ईदुदे दन्तं द्विवचनं प्रगृह्यं स्यात् हरि एकौ विष्णु इवौ गङ्गे अमु अभ्यो मार्ग अस्मात् पराविदूतो प्रज्ञो स्तः अमि ईशाः रामकुशलावमु असाते मात्किम् अमुखेत्र चादयो सप्तमे अद्रव्यार्थश्चादयो निपाताः स्युः प्रादयः एतेऽपि तथा निपात एका जनांग एको निपात आंगर्जा प्रज्ञा स्यात् इ इंद्रा उ उमेशा वाक्य स्मरणयोर नीति आ एवं नु मन्यसे आ एवं कृत तत्र अन्यत नितः आ इ दुस्मरणम् ओस्मरणम् ओत ओदन्तो निपातः प्रज्ञा स्यात् अव ईशाः सम्बुद्धौ साकल्यस्येतावनास्ने सम्बुद्धिनिमित्तकोकारः वा प्रज्ञो वेदिके इतो परे
विष्णु इति विष्णविति मय उङो वा मया परस उङो वाचि किमुक्तं एको स्मरणे साकल्यस्य हरस्वस्य वदान्ता एको हरस्वावास्यु स्मरणे चिं हरसुगिरि समर्थान् स्वरसन्धि चक्र अचक्र यत्र वदान्ता इति किं गौर्यौ अचौराभ्यां द्वे अचः पराभ्यां द्वे फकाराभ्यां परस्योरो द्वे वा स्था गौर्यौ न समासे वा प्रस्वः ऋत्यकः ऋतिभरे अकः प्राग्मध्वा ब्रह्मणसि ब्रह्मार्षि पदान्ते किमारच्छत इति अथा संधि अथ हल संधि इष्टोश्चुनइष्टु सकारता वर्गयोः सकार च वर्गाभ्यां योगे सकार च वर्गस्तः रामस्येते रामश्चिनोति सच्चिर्सार्गिञ्जय सात परस्ता वर्गस्य चत्वं न स्यात् विष्णा प्रश्नः कृष्णइष्टु इष्टोष्टुना योगेष्टु स्यात् रामषष्ठया रामष्टीक्ते पेष्टाटिका चक्रेन्दौगसे कना पदान्ताट्टोर्ना पदान्ताट्टा वर्गात् प्रश्ननामः इष्टोरिष्टु न स्यात् फर्सन्ता सर्वे पदान्तात् किमिट्टे टोष्टिं सर्पिष्टमम् अनाम्नवति नगरी रामिति वाच्यं शरणां शरणवति शरणगर्यः तोषि कना इष्टोत्तम सत्षष्ठः जलां यशो अन्ते पदान्ते जलां यशा स्युवागीसः कयरो नुवास्कि नुवास्को वा कया पदान्तस्य नुवास्कि परं नुवासो वा स्यात् एतन्मुरारिः प्रत्यये भाषायां नित्यं तन्मात्रं चिन्मयं तोरली तावर्गस्य लकारे परे परसवर्णः तल्लयः विद्वान् निखन्नस्यान्नाचकोलः उदास्तम्भो पूर्वस्य उदास्तम्भो परे पुरुषवर्णः समादित्युत्तरस्य पंचमे निर्देशेन क्रियामाणं कायो वर्णान्तरेण अव्यवहितस्य परस्य ज्ञेयम् आदेय परस्य परस्य यद्विहितं तस्यादेव बोध्यम् इति तस्यतः सजरोधनिसवर्णे खला परस्य जलो वा लोपासवर्णे झरि खरिजा खरिजलान्तरासि उत्युदोदस्यता उत्थानम् उत्तम फलम् जय होने तस्यां जया परस्य हस्य वा पुरुषवर्णः नादस्य घोषस्य संहारस्य महाप्राणस्य तादृशो वा चतुर्था वा घरिः सश्चोटी जया परस्य सश्चो वा अडितद्शिव इत्येतदस्वित्वेन कार्ये कृते खर्चेति नकारे तकारा तच्छिवा तत्शिवः तत्त्वमिति वाच्यं तच्छलोकेन होनुस्वारः मान्तस्य पदस्यानुस्वारो हरिं वन्दे नश्चापदान्तः झलि नस्य मस्य च पदान्तस्य झल्यनुस्वारः यशांसि यातेन सहिते झलि किं मन्यते अनुस्वारस्य परसवर्णः स्पष्टं शान्तः वा पदान्तस्य त्वं करोषि तं करोषि मोराय समाः क्वौ किमन्ते राजतौ परे सममस्य मा एव स्यात् सम्राट् हे मपरे वा मपरे हकारे परे मस्य मो वा किं हम लयति यवल परे यवला वा किं ह्यः किं ह्यः किं हवलयति किं हवलयति किं हलादयति किं हलादयति कन्नपरे नः कन्नपरे आकारे मस्य मो वा किं हन्ते किं हन्ते आद्यन्तौ टटितौ तितकितौ यस्योक्तौ तस्य कर्मादाद्यन्ता वैवोष्णः कन्नलो कुक्तुसरि वायुस्ता च द्वितीयसरि पोष्टकं सादेरिति वाच्यं प्राङ्षष्ठः प्राङ्षष्ठः सुगणठषष्ठः सुगणषष्ठः ढासि ढुट् दात् परस्य दुर्भवः षट्सन्तः नश्य स्नान्तात् परस्य दुर्भवः स्नसः संसः शीतुक् पदान्तस्य नस्य परे तुग्वः सै शम्भुः नमो हर्षवादच निमुख नित्यं हर्षवात् परो योनं तदन्तं यत्पदं तस्मात् परस्याच नमुत प्रत्यङ्गात्मा सुगणशीर्षा संयुचितः समासुति समोरुसुति अत्रानुनासिका पूर्वसतु वा अत्र रूपप्रकरणे रो पूर्वस्यानुनासिको वा सुन्नासिकात् परनुस्वारः अनुनासिकं विहाय रो पूर्वस्मात् परनुस्वारागमः खर्वसानयो विसर्जनीयः खरि अवसाने च पदान्तस्य दीर्घस्य विसर्गः सम्भूमुखानां स्ववक्तव्यः संसत्कर्तः पुमाखय्यं परे अं परे खै पुमोरुः पुंसकोकिला पुंसकोकिलः कृतशब्द प्रश्नान् कं परे च विनान्तस्य परस्वरूः न तु प्रशान्त शब्दस्य प्रसाजन्य सः करिचक्रिं त्रायसु अप्रशान्तिं प्रशान्तनोति पदस्येति किं हन्ति नृन्ते नृन्त्यस्य रुह्वापे
पुः आका आपौ च का वर्गे पा वर्गे च विसर्गस्य आका आपौ sta च विसर्गः नृन् आह पाहि नृन् पाहि नृन् आपाहि नृन् पाहि नृन् पाहि तस्य परमामेडितं द्विरूपस्य परमामेडितं स्यात् गानामेडिते गानकारस्वरूपस्यादामेडिते कांस्कान् कांस्कान् छेचा खरस्वस्य छेतु शिवच्छायः पदान्ताद्वा दीर्घः पदान्तात् छेतुर्वा लक्ष्मीच्छाया लक्ष्मीच्छायः इति हल् सन्धिः। अथ विसर्गसन्धिः विसर्जनीयस्यः खरिचक्रित्रायस्व विसर्जनीयस्यः खरिविष्णुस्त्राता वासरी सर विसर्गस्य विसर्गो वः हरिसेते हरिसेते सज्जसोरु कदान्तस्य सदस्य सदस्य रू स्यात् अतो रोडपुल्ताद् पुल्ते अपुल्ताद् महापरस्य रोरु स्यात् पुल्तेति सेवोर्चः खसिजा तथा शिवो वन्द्यः भो भगो अगो आपूर्वस्य यस्मिन् लोपः स्याद्धलि भो देवा भगो नमस्ते अघो याहि रो सुपि आन्यो रेफादेशो न तु सुपि अहरः अहर्गणः रोरि रेफा से रेफे परे लोपः ढ्रलोपे पूर्वस्य दीर्घोणः ढरे पयो लोपनिमित्तयोः पूर्वस्य आळो दीर्घः पुनरन्ते हरिरम्यः सम्भुराहते आहाकिं तृढा वृढा मनः सरस इत्यत्र ऋत्वे गते हसिचेतुत्वे रोरिति लोपे च प्राप्ते विप्रतिषेधे परं कार्यं कुलबलविरोधे परं कार्यं स्यात् इति लोपे प्राप्ते पूर्वत्र सिद्धमिति रोहितस्य सिद्धत्वादुत्तमेव मनोरथः एतत्ततो श्लोपकोर्णे समासे हलि अककार्योर्या तत्तदोर्यः षष्ठस्य लोपो हलि न तु नै समासे एष विष्णुः सा शम्भुः अको किम् एष्मो रुद्रः तदै समासे किम् असा शिवः हलि किम् एषोत्र सोचिलोपे चेत् पात्पूर्णं स इत्यस्य सोर्लोपास्त्यादति पादस्य लोपे सत्येव पूरे सीमां विदधि प्रकृतिं सैषदा सती रामः इति पञ्चसन्धिः।